ଶ୍ରୀ ଭୈରବ କ୍ଷେତ୍ରପାଳଙ୍କର ସକାଳ ଦର୍ଶନ। ପବିତ୍ର ସଂକ୍ରାନ୍ତି ତିଥିରେ। यं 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 यक्षरूपं दशदिशवदनं भूमिकम्पं यमानं सं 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 संहारमूर्तिशिरमुकुटजटाजुट चन्द्रबिम्बं दं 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 दीर्घकायं विकटनखमुखं धैर्यरोमं कराळं पं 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 पापनाशं प्रणमत सततं भैरवं क्षेत्रपालम्। रं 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 रक्तवर्णं कटकटितनुं तीक्ष्णदन्ताकराळं गं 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 घोषघ घटितं गर्गराघोरनादं कं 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 कालरूपं गिदगिदं जगितं कामधेतुं दं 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 दिग्गदेहं प्रणमत सततं भैरवं क्षेत्रपालं लं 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 लम्बदन्तं लललललितं दीर्घजिह्वाकराळं गुं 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 घुं नगनं घुटविकुतमुखं भासुरं भीमरूपं रं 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 रण्डमालं रजितमयमुखं मायमित्रं विलासं नं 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 नग्नरूपं प्रणमत सततं भैरवं क्षेत्रपालं बं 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 भावेगं प्रलतपरिमितं ब्रह्मरूपं स्वरूपं खं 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 खड्गहस्तं त्रिभुवननितिलयं भास्करं भैमरूपं सं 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 खड्गहस्तं सतिकरतबलं चिन्तसम्पूर्णतेजं मं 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 माय माय कुलमकुलकुलं छत्रमूर्तिं सतर्यं बं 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 भूतनाथं किलकिलितं वैक्षदारुं जिभातुलन्तम् अं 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 अन्तरिक्षं प्रणमत सततं भैरवं क्षेत्रपालम्। श्रीं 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 क्षिप्रवेगं दह दह वदनं गर्गितं भूमिकम्पं सं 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 शान्तरूपं सकलशुभकरीं दीलवर्धनरूपं बं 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 बाललीला प्रणमत सततं भैरवं क्षेत्रपालम्। सं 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 सिद्धयोगं सकलगुणमयं देवदेवं प्रसन्नं पं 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 पण्डपापं हरिहरवदनं चन्द्रसूर्यविनेत्रं यं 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 यस्य शतभयहरं सर्वदेवस्वरूपं रं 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 रुद्ररूपं प्रणमत सततं भैरवं क्षेत्रपालम्। हं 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 हसघोषं हसितकहकहारावरुद्रास्त्रादं यं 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 यक्षरूपं सितसनुरवं महाबन्धं चित्तब्रह्मनादं रं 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 रक्तमजं दण्डप्रतिसवदनं पिण्डकस्यास्वदासं सं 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 सिद्धिनाथं प्रणमत सततं भैरवं क्षेत्रपालम्।